नीराजनो गृहे लक्ष्मीराश्रिया मुखे दयामासकं श्रूयते पिबा अन्तर्वैच्छदः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेऽन्तं विश्वशम्भुवं माभ्यामुपतिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाविस्तुलं भक्त्या कोशसन्निभं तस्यान्ते शुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमुखः स्वग्रबुद्धिभजन्तिष्ठन्नाहारमजरकविः तिर्यगोर्धमदस्य तस्या शिखाया मध्ये परमात्मा व्यवस्थिता स ब्रह्म स शिव स हरिश्चेन्द्र स्वक्षर परमस्वराड राजाधिराजाय प्रसंय साहिने नमो वयं वै श्रवणाय कुर्महे समेकां तत्सत्यं वां तत्सर्वं वां तत्तुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्वं वषट्कारस्वमिन्द्रस्वगं रुद्रस्वं विष्णुस्वं ब्रह्मत्वं प्रजापतिः त्वं ददापापो ज्योतिरसमृतं ब्रह्मभोर्भवस्वरम् अथैतं विष्णवे जरं निर्वपति यज्ञो वै विष्णुः यज्ञ एवान्तः प्रतिष्ठति सोऽत्र जहोति विष्णवे स्वाहा यज्ञः स्वाहा प्रतिष्ठाय स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयातु लक्ष्मीं क्षीरसमुद्रराजनयां श्रीरङ्गधामेश्वरीं दासीबोध समस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्र परस्पर सहकार योग्यता फलसिद्धि द्वारा सकल कार्याणां विजयोस्तु स्वामिनः परिपूर्णानुग्रह प्रसाद फलसिद्धिरस्तु यजमानस्य श्यामकिशोर नामधेयस्य अनुराधा नाम्याः सह कुटुंबानां क्षेमश्रेयभयारोग्य ऐश्वर्याभिवृद्धिरस्तु అందరూ కూడా మనసులో మమ్మ అనుకోండి సార్ सह अस्मिन् कार्यकर्तॄणां सर्वसभ्यानां समस्त अधिकारीणां येषु चिप्रयतो भूत्वा जुहुयादाज्यमन्वहं श्रियपञ्चदशश्चरञ्च श्रीमन्महागणाधिपतये नमः येषु चिप्रयतो भूत्वा जुहुयादाज्यमन्वहं भगवान सर्वात्मकः सृष्टि
స్థితి లయ కారిణీ శ్రీ కనకమహాలక్ష్మి దేవత సుప్రీత సుప్రసన్న వరద భవతు. సర్వోపచార శతమానం భవతి శతాయు పురుష శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి. శ్రీ కనక మహర్షి దేవత.
हवामहै रुद्रपात्वं हसः स्वस्ति मित्रावरुणा स्वस्ति पथ्ये रेवती स्वस्ति न इन्द्रश्चारमसाविव पुनर्ददताग्नदा जानता संगमे मही स्वस्ति नन्दाक्षमरुष्णे महद्भूतं वायसं देवतानाम् असुरग्नमिन्द्रसखं समत्सु बृहद्य समहात्काले सूर्यादीना सहस्राक्ष सहस्रपाशं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यं समिधत्कृता शान्तिः भद्रं कर्णे भद्रं पश्येमाहितं सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीर्तमस्तु मा विद्विषावहै ओम शांति शांति शांतिः महादेज दीपोऽयं प्रतिगृह्यताम् दीपलक्ष्मी श्रिये जानश्रियाय श्रियं ओम सुचिप्रयता भूत्वा जुहुयादाज्यमन्वहं श्रियपञ्चदशश्चरञ्च श्रीकामस्ततञ्जपेद श्रीकामस्ततञ्जपेद आनन्दकर्तमश्चैव चिक्लीत इति विश्रुताः ऋषयस्ते सह पुत्रा स्वयं श्रीरेव देवतः पद्मारणे पद्मभूरो पद्माक्षी पद्मसंभवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् विष्णुस्वागं रक्षति चक्रभूर्धं धनुपूर्वं शक्तिर्दक्षिणम् अपरङ्गदुदीचीनन्दकोस्ता वासुकिरन्तरे विघ्नो विघ्नाधीशो प्रसादात् कुबेरोऽभ्य सर्वाभ्य रक्षन्तु श्रीलक्ष्मी निवास योग्यता फलसिद्धिरस्तु श्री कनकमहालक्ष्मी देवी नमः परिपूर्ण ओम स्वस्ति न इंद्रो वृत्रस्रवाः स्वस्ति नो सूर्यादीनां नवानां ग्रहाणां चन्द्रानुकूलतावनसिद्धिरस्तु कैश